साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। एतस्मिन् श्लोके यः अर्थः अस्ति तम् एकां नाटिकां द्वारा पश्यामः आस्वादयन्। नमो नमः। इदानीं वयम् एकः कठोरस्य गर्वस्य राजः कथां प्रस्तुतं कुर्मः। यहाँ हम एक कठोर घमंडी राजा और उसके गुरु की कहानी प्रस्तुत करते हैं, जहाँ गुरु राजा को सबक सिखाते हैं। अहम बहु चतुरवास्मि अहम प्रजाभ्यः ज्ञानं दत्तवान्। राजन्, गुरुः एव ज्ञानं ददाति। गुरुः एव ज्ञानस्य सर्वोत्तम मूलम् अस्ति। अहम मम प्रयत्नेन एव ज्ञानं प्राप्तवान्। अनन्तरम् अहम मम प्रजाः पाठितवान्। एताः प्रजा अपि बहु चतुराः सन्ति। एतस्य देशस्य प्रजाः तो मूर्खाः सन्ति। राजन्, भवान् अपि मूर्खः अस्ति। गुरुदेव, शिष्या, राजन् उचितं करोति वा? न गुरुदेव, राजा अनर्थं करोति। इदानीं वयं किं करिष्यामः गुरुदेव? वयं तस्य अवबोधनं करिष्यामः। अस्तु, तत् वयं कथं करिष्यामः? चिन्ता मास्तु, अहं वदामि। अभी आपने देखा कि कैसे राजा ने अपने अहंकार के कारण गुरु की बात नहीं मानी और कैसे गुरु ने अपने शिष्य को घमंडी राजा को पाठ सिखाने की तरकीब बताई। शिष्याः नगरं गच्छन्ति, तत्र एकः शिष्यः एकम् आपणिकः मिलति। सा शिष्यः आपणिकं कथं वञ्चयति इति पश्यामः। सभी शिष्य नगर जाते हैं। वहाँ एक शिष्य एक दुकानदार के पास जाती है। वह शिष्य दुकानदार को कैसे मूर्ख बनाती है यह देखते हैं। नमस्ते नमस्ते, आगच्छतु आगच्छतु। भवती किम् इच्छति? अहम् एतानि पर्णानि क्रेतुम् इच्छामि। एतेषां मूल्यं किम्? सहस्रवर्णानां मूल्यं 60 रूप्यकाणि अस्ति। अस्तु। एतत् 100 रूप्यकाणि स्वीकरोतु। इदानीं मां 100 पर्णानि ददातु। 100 पर्णानि? परिवेश 900 कदा स्वीकरोतु? अहं मम पुत्रीं प्रेषयामि, कृपया तस्यै ददातु। आम् आम् अस्तु।
अनन्तरं मम पुत्री एतत् पत्रं दर्शयिष्यति, अपि च शेषनवशत् आनेष्यति। धन्यवादः। धन्यवादः। इदानीमहं वस्त्राणि क्रेतुं गच्छामि। नमो नमः। स्वागतं भगिनी, स्वागतम्। आगच्छतु। भगिनी, भवती किम् इच्छति? शाटिकां चोलं च दर्शयति वा? शाटिका चोलम्, अस्तु। पश्यतु। सुन्दरम्। युतकमुरुकं च दर्शयतु। युतकम्, अस्तु। एतेषां मूल्यं किम्? सहस्ररूप्यकाणि भगिनी। तावदधिकं वा? इदानीं तु सर्वम् अधिकमेव भगिनी। अस्तु। एतत् 100 रूप्यकाणि स्वीकरोतु। 100? तिष्ठतु। तदनन्तरं शेषनवशत् आम् आम्। तस्मात् आपणात् स्वीकरोतु। अस्तु। मम पुत्री मीरा तत्र गत्वा अन्यानि रूप्यकाणि स्वीकरोतु। अस्तु। मीरा, पुत्री मीरा, पर्णापणं गत्वा 900 रूप्यकाणि आनयतु। मीरा, पुत्री मीरा, पर्णापणं गत्वा 900 रूप्यकाणि आनयतु। अस्तु पितः, इदानीम् अहं गच्छामि। कृपया एतत् पत्रं तम् आपणिकं दर्शयतु। अस्तु। नमस्ते नमस्ते, आगच्छतु। भवत्याः नाम किम्? मम नाम मीरा। मीरा, बहु सम्यक्। बालिका किम् इच्छति? आम् 900 ददामि। कृपया 1 घण्टा अनन्तरम् आगच्छतु। अहं गणनां कृत्वा स्थापयामि। अस्तु। पुत्री मीरा, 900 रूप्यकाणि प्राप्तवती वा? शेषरूप्यकाणि 1 घण्टा अनन्तरं ददामि इति आपणिकः उक्तवान्। अस्तु। इदानीमहं गच्छामि। धन्यवादः। एका घण्टा अनन्तरम्। इदानीं तु 1 घण्टा पर्यागता अस्ति। अहं पर्णापणं गत्वा मम शेषरूप्यकाणि प्राप्तवती। नमस्ते। नमस्ते, आगच्छतु। मम 900। आम्। अन्यानि 900 पर्णानि स्वीकरोतु। किं? पर्णानि? आम्। भवान् उन्मत्तः वा? मम धनं ददातु। पर्णानि। धनं? कस्य धनं? 900 पर्णानि ददातु इति एव सा उक्तवती। एतानि पर्णानि गृहीत्वा गच्छतु। तिष्ठ महोदय, भवान् एतत् पत्रं दृष्टवान्, तदनन्तरं शेषधनं दातुम् अङ्गीकृतवान्। मां पत्रं दर्शयतु। पश्यतु। पत्रे रूप्यकाणि लिखितमस्ति वा पर्णानि लिखितमस्ति? पत्रे रूप्यकाणि लिखितमस्ति वा पर्णानि लिखितमस्ति? पत्रेण रूप्यकाणि लिखितमस्ति।
नौशत पर्णानि स्वीकरोतु। अन्यः शिष्यः एकं तक्षकं मिलति, सा शिष्या तक्षकं कथं वंचयति इति पश्यामः। दूसरी शिष्या एक कारपेंटर के पास जाती है, वो शिष्या कारपेंटर को कैसे मूर्ख बनाती है यह देखते हैं। हरि ओम, सुप्रभातम्। नमस्ते भगिनी, स्वागतम्, आगच्छतु। धन्यवादः। कथम् अस्ति एतत् उत्पीठिका? बहु सम्यक् अस्ति। अहं राज्ञः तक्षकः, सर्वोत्तम तक्षकः, सर्वोत्तम तक्षकः। अस्तु, कथम् अस्ति एतत् तालम्? एतत् तालं बहु विशालम् अस्ति। वयम् एकं नरं कीलितुं शक्नुमः। एवं वा? भवान् एकं नरं कीलितुं शक्नोति? अहम् आम्, अहं दर्शयामि। भवन्तम् अपि कीलितुं शक्नोमि वा? आम्, मम अपि कीलितुं शक्नोति। उद्घाटयतु महोदय, उद्घाटयतु, उद्घाटयतु महोदय, उद्घाटयतु महोदय, महोदय, उद्घाटय, उद्घाटय। महोदय उद्घाटयतु। सा मां वञ्चयति, सा मां वञ्चयति, सा मां वञ्चयति। तक्षकः आपणिकः च राजानां मिलन्ति, ते राजानां निवेदयन्ति, वयं सर्वे मूर्खी भवन्ति। कारपेंटर और दुकानदार राजा के पास जाते हैं। वह राजा को बोलते हैं कि हमें मूर्ख बनाया गया था। प्रणाम राजन, प्रणाम। कथमस्ति सर्वं? न कुशलं महाराज, न कुशलं। किं वदति? मम रूप्यकाणि लुप्तं भवति। किं कति रूप्यकाणि? 900 रूप्यकाणि राजन, 900। अग्रे। आगच्छतु आगच्छतु, भवान् श्रेष्ठः तक्षकः, कः विशेषः? एकः मनुष्यः मां कीलितुं, मनुष्यः मां वञ्चयति। किं वदति? कथमेतत् अभवत्? अहं बहु चतुरमस्मि, बहु चतुरास्मि अहम्। अहं तान् चोरान् गृहीष्यामि। चिन्ता मास्तु, चिन्ता मास्तु। राजा गुप्तवेषो धृत्वा नगरं गच्छति। तेषाम् एकः शिष्यः राजानं कथं वंचयति इति पश्यामः। राजा अपने भेष बदलकर नगर जाते हैं। वहाँ राजा को ही शिष्या कैसे उल्लू बनाती है यह देखते हैं।
अत्र कोऽपि जना न पश्यामि। भवती किम् अत्र फलानि विक्रीणति? भवती किम् अत्र फलानि विक्रीणति? अहं फलानि न विक्रीणामि। अहं वञ्चकान् अन्वेष्यामि। अद्य तान् वञ्चकानां प्रतिबन्धं करोमि इति मम सङ्कल्पः। भवती भवती चोरान् दृष्टवती वा? आम्, परन्तु अहं कोऽपि न उक्तवती। किं राजानम् उक्तवती वा? राजानम्? राजानमपि न उक्तवती। एषः देशस्य राजानं कोऽपि न जानाति। सः सदैव वदति, अहं बहु चतुरः अस्मि, बहु चतुरः अस्मि अहम्। पानीयं स्वीकरोतु, स्वीकरोतु। धन्यवादः, धन्यवादः। अहमपि चोरान् द्रष्टुं शक्नोमि वा? अहमपि चोरान् द्रष्टुं शक्नोमि वा? आम्, अद्य ते वञ्चकाः एतस्मिन् मार्गे आगच्छन्ति। यदा ते समीपम् आगच्छन्ति, अहं वदामि, कुत्र वृणोमि? एतस्यां गोण्यां वृणोतु। किं करोति? किं करोति? उद्घाटयतु, उद्घाटयतु, उद्घाटयतु। गुरुदेव, मम शिष्या भवन्तं प्रजाञ्च वञ्चयन्ति स्म। भवान् बहु चतुरं नास्ति। अहं तत् एव अवबोधितवान्। इदानीम् अहं मम दोषान् जानामि। अहं बहु चतुरः नास्ति। गुरुदेव एव श्रेष्ठः परमेश्वरः। राजन्, गर्वः निश्चयेन पतति। वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणं यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते, चन्द्रः सर्वत्र वन्द्यते, चन्द्रः सर्वत्र वन्द्यते। गुरुदेवो महेश्वरः, गुरुः साक्षात् परब्रह्म, तस्मै श्री गुरवे नमः। यदि कस्मिन् ज्ञानाय लोभः अस्ति तत्तु उचितं, परन्तु गर्वः निश्चयेन पतति। गुरुः ज्ञानाय सर्वोत्तम मूलम अस्ति। ज्ञान के लिए लोभी होना अच्छी बात है, लेकिन घमंड इंसान को बर्बाद कर देती है। इसलिए गुरु ही ज्ञान के सर्वोत्तम मूलम है।